प्रचुरान्तर प्रवचनं फणिराट् उपशुश्रुवान् सनकादिमुनिः गगनेऽल्पदृष्टवपुरत्र जनैः त्वरितं निलीन रुचिरापपदम् अतिचित्रधाम्नि निजधाम्नि रतं ससहस्रमस्तकमनन्तममुम् मुनयोऽभिवाद्य विनयाभरणाः वरमन्वयुञ्जत तदर्थमिमम् भगवत्तमस्य विपुलप्रमतेः समयं मनोहरतमं जगति महितं भवद्भिरपि लोकपते पठतां मुहुः फलमुदेष्यति किम् अधिकारिणां फलमलं विदुषां भवति प्रवृत्तिरतिवीर्यवती इति तत्फलं सफलसङ्कथनो भगवान् प्रपञ्चयतु भूरिदयः इति तैरुदीरितमुदारमतिः वचनं निशम्य स जगादगिरम् शृणुतादरेण महनीयतमं महनीयपादसमयस्य फलम् त्रिदिवादिलभ्यमपि नास्य फलं कथितं कृशेरिव पलालकुलं स्वफलं तु मुक्तिपदं शुकशारदादि परमार्थविदाम् परमागमार्थवरशास्त्रमिदं भजताममानवकलारचितं वृजतामहो परमवैष्णवतां रतये स्वलोकमजितो दिशति ननु तत्र विश्वविभवैकपदं प्रतिभाति पूर्णपुरुषस्य पुरी उपलभ्यते यदुपमानपदं प्रतिबिम्बमेव मणिवप्रगतम् सितसौधसन्ततिरुचा स्फुरिता परितोरुणाश्मगृहपङ्क्तिरुचिः इह मच्छरीरवलये लसिताम् अनुयाति मूर्तिमसुरासुहृतः शबलावलीकघटितस्फटिकद्युतिभिर्हरिन्मणिमयी वलभी प्रतिसद्मभाति यमुना मिलिता सितसौरसैन्धवपयोभिरिव यदि न भविष्यदिह विभ्रमता नियमो जनस्य निलयावलिषु विकटाविटङ्ककृतपत्रिततिः कृतकेत्यवैक्ष्यत कथञ्चन नो विविधस्तु लोपगतचित्रपटी सुवितानलं विमणिदामगणः शरणान्तरेष्वधिकपूरणतः प्रचकास्ति विभ्रम इवावगलन् विमलाकृतिः प्रकृतिरेव महामणिहेममय्यखिलवस्तुमयी इह सम्भवेत् सकलकान्तिरसः कथितोऽधिकोक्तिभिरतः कविभिः तदनादिकालमितमुक्तिरतेः अगणय्य शम्भुमुखसङ्घततेः नगरैर्महापुरमसंहतिमत् लसति प्रभोरयमहो महिमा भवनं विभाति भुवनैकपतेः भुवनत्रयाद्भुतगणातिशयी वरमन्दिरप्रकरमध्यगतं द्विजमण्डलस्थ शशिमण्डलवत् स्वयमिन्दिरैव पतिमानकरी ग्रहकर्म यत्र कुरुते सुतराम् अपि किङ्करी दशशती महिता श्रियमत्र वर्णयति वेश्मनिकः कमलापतिः कमलया मलया कमनीयया कमललोचनया अमृता हि राजमृदुभोगगतः स्वरतोऽपि तत्र रमते परमः तरुणप्रभाकरसहस्ररुचं कनकाम्बरं मणिमयाभरणं हसिताननेन्दुमरविन्ददृशं तमरीन्द्रधारिणमनुस्मरत
गणयेद्रमास्य न गुणानखिलान् चतुराननश्चतुरवागपिनो न वयं सहस्रवदना अपि तान् अपरोदितानति वदेम पुनः विधयो विहङ्गपतयो गणिता रमणीयुताश्च फणिपेन्द्रमुखाः परयोग भूरि सुखभोगमिता अवलोक्य तं दधति मोदरसम् स चतुर्भुजा वनजपत्रदृशो वरवेशिणोऽत्र सपिशङ्गपटाः अरुणप्रभाश्च तरुणाभ्ररुचो विचरन्ति नाथ रुचयः पुरुषाः भगवत् समीपमुपयातवतां प्रमदो न केवलमलब्धतुलः अपि तस्य लोकमतिलोकगुणं भजतां सुदुर्लभमभूरिशुभैः न भवन्ति यत्र मृतिजन्मजराः त्रिविधं भयं किमुत दुःखगणः अपरञ्च किञ्चिदशुभं न भवेत् न गुणादि तत्प्रभवमूलमपि अनुभूयते सुखमनन्तसखैः सकलैरलं मतिपदं सततम् अपि तारतम्यसहितैः स्वगुरुप्रवणैः परस्परमुरुप्रणयैः अतिसुन्दरासुरभयः पुरुषाः हरिचन्दनेन नवचन्द्ररुचा चलचारुचामरधरानुचरा विचरन्ति नित्यतरुणा इह ते सविलासलास्य परितुष्टदृशो मृदुगीतवाद्यमुदितश्रवणाः अनुरञ्जयन्ति नवकञ्जदृशो रमणा अमीश्वरमणीस्तरुणीः परिणायकानुपवनाभिमुखान् ननु निस्सरन्ति हरिणीनयनाः विमलाद्विमानवलयाच्छनकैः शशिमण्डलादिवरुचोरुचिराः अरुणाश्मवर्णतनवस्तनवः शुभहारसन्निभरुचोत्रपराः हरिनीलनीलरुचयोऽप्यपराः प्रकटीभवन्ति विविधाभरणाः सुचिरद्युतिर्दधति सूक्ष्मतरं स्वयमम्बरं च खलु बिभ्रति याः शुकनिस्वना ध्रुवमिमा अपराः सुपयोधरा जलधरावलयः समतीतविद्रुमभुवां सुदृशां पदपल्लवाग्र्यनथरक्तरुचिः परभागतस्फटिककुट्टिमभूः प्रकटीकरोति न पुरा प्रकटाः हरिणीदृशां सुवसनानि बृहत् सुनितम्बबिम्बरुचिरोरुरुचा शबलद्युतीनि मदनस्य जगज्जय वैजयन्त्य इति निश्चिनुमः करपल्लवैस्तरलितैर्ललितैः असकृत्कणत्कनककङ्कणकैः नवरोमराजिवलिवल्गुमृदु प्रतनूदरैरतिमनात्तरलैः कुचकुम्भपूर्णतरकान्तिसुधा रसशेषबिन्दुविसरच्छविभिः वरहारराजिभिरुतानुपदं प्रतिलोढिताभिरशनैरुरसी अपि लीलया कुवलयोल्लसितैः अपरैः करैः सहचरीनिहितैः वदनैः शुचिस्मितकटाक्षरसैः चलकुण्डलोल्लसितगण्डयुगैः प्रगतासुतासुरणितैरशना मणिनूपुरैरिव पुरागदिताः अनुवीक्षितुं तनुविलासमिमं तरुणा भवन्त्यथ निवृत्तमुखाः अनुपालिता स्वदयितैर्दयिताः कथमप्युपेत्य कुचभारनताः शनकैः पुनस्तदवलम्बबलात् किल ता विशन्ति परमोपवनम्।
हसित प्रसून निकरोरुभर प्रणमत्सुवर्णमणि सर्वतरून् उपगूहयन्नमृत सिन्धु सखः पवनो न कस्य सुखमेधयति उपचारनन्दनमिदं द्युवनं नियमेन नन्दयति यन्न जनं परमेव नन्दनमुपेन्द्रवनं सकलं सदा यदभिनन्दयति वरपारिभद्रकसुकल्पतरु वृजपारिजात हरिचन्दनवत् सहितं समाधिपदताननगैः परिभूषयन्ति तदहो ऋतवः स्मितमाधवी कुसुमरम्यतरौ नवचम्पकादिकुसुमोल्लसितौ मधुमाधवौ मधुपगीर्मधुरौ मधुजित्प्रियान् प्रमदमानयतः नवमल्लिकास्रजमभीष्टतमः शुचिसम्भवां प्रणयिनी शिरसि कलयन् स्वयं न कुशलेति किल प्रतिघट्टयच्चुरुकुचामुरसा मधुरस्वरास्ततपत्रतति प्रकटान्तपङ्क्तिधृतनेत्ररुचः शिखिनोऽनुयान्ति सहस्रदृशं जलदर्तु लक्ष्मनिजनृत्तमहे शरदोल्लसत्कुवलये क्षणया विकचारविन्दरुचिराननया प्रियया च शोभनशुकस्वनया रमते जनो मुखरहंसकया अभिनन्दयन् हिमऋतुं सुसखा स्फटिकाचलच्छलहिमाधिकृतं फलिनीकुलं कुसुमयन् शिशिरो हसतीव फुल्लनवकुन्दरुचा हिमशीतवर्षपरितापपुरःसरदोषमूलमिह नर्तुगणः प्रियमेव साधयति नित्यमहो सविमुक्तिमानिति विमुक्तिमताम् अमृतस्रगुत्तमफलप्रसवान् अमृताय तत्र जनतार्पयति उपभोक्तुमप्यविधिबन्धवशा प्रकृतिं प्रयाति सकलोऽपि सदा प्रमदातिरेकमुपयातवता प्रमदागणेन चरतोपवने उपगीयते स्म मधुरं मधुजित् चरितं सकान्तततिना सततम् ललना ललन्त्यभिवरं प्रवरा ललितालुनन्ति कुसुमानि पराः इतरास्रजो विरचयन्ति पतीन् अनुरञ्जयन्ति न हि काश्चन नो वनलीलया विविधया मुदिताः तरुणा घनस्तननतास्तरुणीः सुलतालयेषु परिरभ्य रतिं वदनारविन्दमधुपादधति रसिकाः सुधाप्सु सरसीषु ततो ऋतनूपुरानुकृतसारसकाः विहरन्ति साकमवगाह्य धवैः जलमड्डुकोत्सवः सद्वदनाः विविधा विधाय विकृतिः सलिले विकटेषु विद्रुमतटेषु गताः सुरभिं सुवर्णमथ वर्णकमा ददते सखीकरगतं महिलाः जघनां शुकैरवयवाभरणैः कुचकुङ्कुमैश्च कचमाल्यवरैः नयनाञ्जनैरपि मिथोब्जदृशां घटितैरलं कृतिरलं क्रियते तनुमध्यमानि जगृहाणि गताः सममात्मनामसु समैरसमैः अमृतं पिबन्त्यसुलभं भविभिः चषकैर्महारजतरत्नमयैः मृदुकं व्रशय्यमनुरागवतां मणिमञ्चमञ्चितदृशोऽवसरे पतिचोदिता अधिरुहन्ति शनैः विनयो हि भूषयति सर्वरसम् अभिकान्तमुन्नमितकान्तकुचा
किल बध्नति सकुसुमां कबरीं सुमुखी सुलक्ष्य भुजमूलबलिः परिरभ्यते प्रणयनातिरसात् पृथुरुत्ततुङ्गकठिनो रसिजद्वयवारितायतनिजान्तरयोः भुजयोर्युगेन रमणो रमणीं परिरभ्य कोत्र रमयेन्न सुखी स्मितफुल्लमुल्लसितचिल्लिलसन् मणिकुण्डलं मृदुकटाक्षपटु निभृतो निरीक्ष्य सुचिरं सुतनोः प्रतिचुम्बति प्रियतमो वदनम् नतमुन्नमय्य मुखचन्द्रमसं परिरम्भसम्भृतमुदा सुदृशः उपरम्यतेन तरुणेन चिरं मधुराधरामृतरसं पिबता सुरतोत्सवोत्सुकतया त्वरयन् करपल्लवं निवसनग्रहणे कररुद्धमायतदृशः सहसा त्वरयत्यथ द्विगुणमिष्टतमः रभसावपातितपृथुरसिजः परिरभ्य तत्क्षणवियाततरः मणितादिसौरतवितानपटु रमयत्यमून् युवति सङ्घमुत अतिलौकिकान् रमयतो रमणान् रमयन्त्यलौकिकगुणाललनाः अनुरूपरूपमतिलोकसुखं तदलौकिकं निधुवनं लसति नरतिश्रमादिखचितानियमात् विरहौ व्यथापि न वधूवरयोः प्रतिकामिनी प्रणयतः कलहो न समस्तदोषरहिते हि पदे सुखसंविदात्मकतया वपुषां सुरभित्वमेव बहिरन्तरपि हरिधाम्नि दम्पतिगणस्य ततो ननु मान्यतेऽपि मुनिभिः सुरतम् शृणुताप्यलोकविषयं विषयं सकलस्य मुक्तनिकरस्य दृशाम् वपुरिन्दिरापतिरमन्दरसं ननु सुन्दरं प्रकटयत्यनिशम् मणिराजिराजितमहामुकुटं शितिकान्तकुन्तलसहस्रतयम् अलिकार्धचन्द्रविलसत्तिलकं श्रवणोल्लसन्मकरकुण्डलयुक् परिपूर्णचन्द्रपरिहासिमुखं जलजायताक्षमरुणोष्ठपुटम् हसितावलोकललितैरतुलैः अभिनन्दयत् प्रणतमात्मजनम् नवकम्बुकण्ठमहिमांशुमहो महिमोपलेन्द्रवरहारधरम् रमणीयरत्नगणविद्धलसत् वलयाङ्गुलीयकवराङ्गदवत् रविचक्ररुक्प्रकरचक्रकरं विधुबिम्बकम्बुमधुराम्बुरुहं ज्वलनज्वलद्गदमुदारधनुः पृथुवृत्तहस्तमतिताम्रतलम् वरपीवरांसमधिराजदुरो मणिमण्टपाग्र्यविलसत्कमलं सजगद्विसप्तकतनूदरकं शुभनाभिकञ्जगतकालिनुतम् अतिकान्तकाञ्चिपदकान्तिमिलत् तपनीयभङ्गरुचिपिङ्गपटम् वरहस्तिहस्तसदृशोरुयुगं क्रमवृत्तचारुतरजङ्घमुत वरनूपुरं परमरुक्प्रपदं नवविद्रुमद्युतिनखाङ्गुलिमत् अरिवारिजध्वजकलङ्कलसत् पदपांसुपावितजगत्त्रितयम् निखिलागमावगमितैरमितैः सुखसंविदादिभिरनन्तगुणैः प्रपदादिकान्तसकलावयवाकृतिभिः सदैक्यवददोषलवम् अधिकारिणां गुणविशेषवशात् द्विपदाद्यनन्तचरणान्ततया अतिभासितं घनगुणापघनैः
इतरैश्च तत्तदुचितैरुचिरैः नवभानुभाः कनककान्तिपरं वरहारहारिहरिनीलहरित शबलप्रभादिविविधद्युतिमत् सुखबोधसौरभसुरूपगुणम् आश्चर्यरत्नेष्वधिकं जगत्त्रयेऽप्याश्चर्यमाश्चर्यमहो मुहुर्मुहुः सौन्दर्यसारैकरसम्भ्रमापतेः रूपं सदानन्दयतीह मोक्षिणः युज्यते यज्ञशीलैः स यज्ञः प्राज्ञमध्ये परः प्रोच्यतेऽन्यैः गीयते गेयकीर्तिः सुगीतैः विध्यबद्धैः सदानन्दसान्द्रैः वैकुण्ठे ते श्रीविशेषाजनानाम् अत्याश्चर्यं चित्तवाचामभूमिः वैकुण्ठे ते श्रीविशेषाजनानां मुक्तश्लाघ्ये युक्तमेतादृशत्वम् यं यं सुखी कामयतेऽर्थमत्र संकल्पमात्रात् सकलोऽपि स स्यात् इत्येव वेदा अपि वेदयन्ति मुक्तिं ततः को विभवातिरेकः महानन्दतीर्थस्य भाष्यभावं मनोवाग्भिरावर्तयन्ते स्वशक्त्या सुराद्या नरान्ता मुकुन्द प्रसादात् इमं मोक्षमेते भजन्ते सदेति इति श्रीमत्कविकुलतिलक त्रिविक्रम पंडिताचार्य सुत श्रीनारायण पंडिताचार्य विरचिते श्री सुमध्व विजये महाकाव्ये आनन्दाङ्के 11 सर्गः।